शिवसताष्टनाम स्तोत्रम्। विश्वेशः खण्डपरशुः शिवः शीतांशुभूषणः अखण्डनगकोदण्डश्चण्डिकेशप्रियो हरः गम्भीरो गगनान्तस्थः स्थाणुः सर्वशरीरगः ऊर्ध्वरेता महावीर्यो गणनाथोऽम्बिकाप्रियः जटाधरोऽन्धकहरस्त्रिशूली नीललोहितः गरादनो विरूपाक्षो भवः संसाररोगहृत् वसनाशो भगाक्षिघ्नो वामनो मन्मथान्तकः भवामयहरो योगी कर्ता सर्वस्वतन्त्रवान् अणोरणीयान् वरदो महतोऽपि महत्तरः सर्वतुर्कारको धन्वी कञ्जजातोत्तमाङ्गधृक् विष्णुनेत्रप्रपूज्याङ्घ्रिर्मधुसूदनसूदनः विचाररहितो मानी मनस्वी कालनाशनः सोमसूर्याग्निनयनो भीमो भव्यो युगान्तकृत् सरस्यो धूम्रकेशाङ्गो बभ्रुशो भयहारकः वाताशनधरो गर्तो कैलासनिलयः स्वराट् तुराषाट्पूजितपदो वेदवाजिप्रियो युवा सनातनदीनदयो वसुषेणः प्रसादकृत् स्तुतिप्रियो वास्तुपोथ हव्यकव्यभुगेश्वरः व्योमकेशो वामदेवः कृत्तिवासाः प्रभेदनः पशूनां पतिरातन्यो विघसाशी मखान्तकः आषाढः पार्वतीनाथो घोररुद्रो महेश्वरः कपालपाणिर्मृगधृका पादुका पादपद्मभूः वेनो वैन्यो वैद्युतात्मा गतिदो मुक्तिदायकः विषाभरणभूषाढ्यो मृडो परिदृढोऽन्तकः पत्राविच्छेदको देवो वेदगीतः पुरान्तकः विरागो विकटो मुण्डस्तण्डुप्रीतो भयावहः विशालवक्षा भक्ताढ्यस्त्रिपुण्ड्रललितालिकः चक्षुःस्रवो महाहारो रुद्राक्षवलयोज्ज्वलः गणाधिपो गणश्रेष्ठः शतधन्वा सहस्रधृक् विश्वेशः खण्डपरशुः शिवः शीतांशुभूषणः अखण्डनगकोदण्डश्चण्डिकेशप्रियो हरः गम्भीरो गगनान्तस्थः स्थाणुः सर्वशरीरगः ऊर्ध्वरेता महावीर्यो गणनाथोऽम्बिकाप्रियः जटाधरोऽन्धकहरस्त्रिशूली नीललोहितः गरादनो विरूपाक्षो भवः संसाररोगहृत् वसनाशो भगाक्षिघ्नो वामनो मन्मथान्तकः भवामयहरो योगी कर्ता सर्वस्वतन्त्रवान् अणोरणीयान् वरदो महतोऽपि महत्तरः सर्वतुर्कारको धन्वी कञ्जजातोत्तमाङ्गधृक् विष्णुनेत्रप्रपूज्याङ्घ्रिर्मधुसूदनसूदनः विचाररहितो मानी मनस्वी कालनाशनः सोमसूर्याग्निनयनो भीमो भव्यो युगान्तकृत् सरस्यो धूम्रकेशाङ्गो बभ्रुशो भयहारकः वाताशनधरो गर्तो कैलासनिलयः स्वराट् तुराषाट्पूजितपदो वेदवाजिप्रियो युवा सनातनदीनदयो वसुषेणः प्रसादकृत् स्तुतिप्रियो वास्तुपोथ हव्यकव्यभुगेश्वरः व्योमकेशो वामदेवः कृत्तिवासाः प्रभेदनः पशूनां पतिरातन्यो विघसाशी मखान्तकः आषाढः पार्वतीनाथो घोररुद्रो महेश्वरः कपालपाणिर्मृगधृका पादुका पादपद्मभूः वेनो वैन्यो वैद्युतात्मा गतिदो मुक्तिदायकः विषाभरणभूषाढ्यो मृडो परिदृढोऽन्तकः पत्राविच्छेदको देवो वेदगीतः पुरान्तकः विरागो विकटो मुण्डस्तण्डुप्रीतो भयावहः
विशालवक्षा भक्ताढ्यस्त्रिपुण्ड्रललितालिकः चक्षुः स्रवो महाहारो रुद्राक्षवलयोज्ज्वलः गणाधिपो गणश्रेष्ठः शतधन्वा सहस्रधृक् विश्वेशः खण्डपरशुः शिवः शीतांशुभूषणः अखण्डनगकोदण्डश्चण्डिकेशप्रियो हरः गम्भीरो गगनान्तस्थः स्थाणुः सर्वशरीरगः ऊर्ध्वरेता महावीर्यो गणनाथोऽम्बिकाप्रियः जटाधरोऽन्धकहरस्त्रिशूली नीललोहितः गरादनो विरूपाक्षो भवः संसाररोगहृत् वसनाशो भगाक्षिघ्नो वामनो मन्मथान्तकः भवामयहरो योगी कर्ता सर्वस्वतन्त्रवान् अणोरणीयान् वरदो महतोऽपि महत्तरः सर्वतुर्कारको धन्वी कञ्जजातोत्तमाङ्गधृक् विष्णुनेत्रप्रपूज्याङ्घ्रिर्मधुसूदनसूदनः विचाररहितो मानी मनस्वी कालनाशनः सोमसूर्याग्निनयनो भीमो भव्यो युगान्तकृत् सरस्यो धूम्रकेशाङ्गो बभ्रुशो भयहारकः वाताशनधरो गर्तो कैलासनिलयः स्वराट् तुराषाट्पूजितपदो वेदवाजिप्रियो युवा सनातनदीनदयो वसुषेणः प्रसादकृत् स्तुतिप्रियो वास्तुपोथ हव्यकव्यभुगीश्वरः व्योमकेशो वामदेवः कृत्तिवासाः प्रभेदनः पशूनां पतिरातन्यो विघसाशीमखान्तकः आषाढः पार्वतीनाथो घोररुद्रो महेश्वरः कपालपाणिर्मृगधृका पादुका पादपद्मभूः वेनो वैन्यो वैद्युतात्मा गतिदो मुक्तिदायकः विषाभरणभूषाढ्यो मृडो परिदृढोऽन्तकः पत्राविच्छेदको देवो वेदगीतः पुरान्तकः विरागो विकटो मुण्डस्तण्डुप्रीतो भयावहः विशालवक्षा भक्ताढ्यस्त्रिपुण्ड्रललितालिकः चक्षुः स्रवो महाहारो रुद्राक्षवलयोज्ज्वलः गणाधिपो गणश्रेष्ठः शतधन्वा सहस्रधृक् विश्वेशः खण्डपरशुः शिवः शीतांशुभूषणः अखण्डनगकोदण्डश्चण्डिकेशप्रियो हरः गम्भीरो गगनान्तस्थः स्थाणुः सर्वशरीरगः ऊर्ध्वरेता महावीर्यो गणनाथोऽम्बिकाप्रियः जटाधरोऽन्धकहरस्त्रिशूली नीललोहितः गरादनो विरूपाक्षो भवः संसाररोगहृत् वसनाशो भगाक्षिघ्नो वामनो मन्मथान्तकः भवामयहरो योगी कर्ता सर्वस्वतन्त्रवान् अणोरणीयान् वरदो महतोऽपि महत्तरः सर्वतुर्कारको धन्वी कञ्जजातोत्तमाङ्गधृक् विष्णुनेत्रप्रपूज्याङ्घ्रिर्मधुसूदनसूदनः विचाररहितो मानी मनस्वी कालनाशनः सोमसूर्याग्निनयनो भीमो भव्यो युगान्तकृत् सरस्यो धूम्रकेशाङ्गो बभ्रुशो भयहारकः वाताशनधरो गर्तो कैलासनिलयः स्वराट् तुराषाट्पूजितपदो वेदवाजिप्रियो युवा सनातनदीनदयो वसुषेणः प्रसादकृत् स्तुतिप्रियो वास्तुपोथ हव्यकव्यभुगीश्वरः व्योमकेशो वामदेवः कृत्तिवासाः प्रभेदनः पशूनां पतिरातन्यो विघसाशीमखान्तकः आषाढः पार्वतीनाथो घोररुद्रो महेश्वरः कपालपाणिर्मृगधृका पादुका पादपद्मभूः वेनो वैन्यो वैद्युतात्मा गतिदो मुक्तिदायकः विषाभरणभूषाढ्यो मृडो परिदृढोऽन्तकः
पत्राविच्छेदको देवो वेदगीतः पुरान्तकः विरागो विकटो मुण्डस्तण्डुप्रीतो भयावहः विशालवक्षा भक्ताढ्यस्त्रिपुण्ड्रललितालिकः चक्षुःस्रवो महाहारो रुद्राक्षवलयोज्ज्वलः गणाधिपो गणश्रेष्ठः शतधन्वा सहस्रधृक् विश्वेशः खण्डपरशुः शिवः शीतांशुभूषणः अखण्डनगकोदण्डश्चण्डिकेशप्रियो हरः गम्भीरो गगनान्तस्थः स्थाणुः सर्वशरीरगः ऊर्ध्वरेता महावीर्यो गणनाथोऽम्बिकाप्रियः जटाधरोऽन्धकहरस्त्रिशूली नीललोहितः गरादनो विरूपाक्षो भवः संसाररोगहृत् वसनाशो भगाक्षिघ्नो वामनो मन्मथान्तकः भवामयहरो योगी कर्ता सर्वस्वतन्त्रवान् अणोरणीयान् वरदो महतोऽपि महत्तरः सर्वतुर्कारको धन्वी कञ्जजातोत्तमाङ्गधृक् विष्णुनेत्रप्रपूज्याङ्घ्रिर्मधुसूदनसूदनः विचाररहितो मानी मनस्वी कालनाशनः सोमसूर्याग्निनयनो भीमो भव्यो युगान्तकृत् सरस्यो धूम्रकेशाङ्गो बभ्रुशो भयहारकः वाताशनधरो गर्तो कैलासनिलयः स्वराट् तुराशाट्पूजितपदो वेदवाजिप्रियो युवा सनातनदीनदयो वसुषेणः प्रसादकृत् स्तुतिप्रियो वास्तुपोथ हव्यकव्यभुगेश्वरः व्योमकेशो वामदेवः कृत्तिवासाः प्रभेदनः पशूनां पतिरातन्यो विघसाशीमखान्तकः आषाढः पार्वतीनाथो घोररुद्रो महेश्वरः कपालपाणिर्मृगधृका पादुका पादपद्मभूः वेनो वैन्यो वैद्युतात्मा गतिदो मुक्तिदायकः विषाभरणभूषाढ्यो मृडो परिदृढोऽन्तकः पत्राविच्छेदको देवो वेदगीतः पुरान्तकः विरागो विकटो मुण्डस्तण्डुप्रीतो भयावहः विशालवक्षा भक्ताढ्यस्त्रिपुण्ड्रललितालिकः चक्षुःस्रवो महाहारो रुद्राक्षवलयोज्ज्वलः गणाधिपो गणश्रेष्ठः शतधन्वा सहस्रधृक् विश्वेशः खण्डपरशुः शिवः शीतांशुभूषणः अखण्डनगकोदण्डश्चण्डिकेशप्रियो हरः गम्भीरो गगनान्तस्थः स्थाणुः सर्वशरीरगः ऊर्ध्वरेता महावीर्यो गणनाथोऽम्बिकाप्रियः जटाधरोऽन्धकहरस्त्रिशूली नीललोहितः गरादनो विरूपाक्षो भवः संसाररोगहृत् वसनाशो भगाक्षिघ्नो वामनो मन्मथान्तकः भवामयहरो योगी कर्ता सर्वस्वतन्त्रवान् अणोरणीयान् वरदो महतोऽपि महत्तरः सर्वतुर्कारको धन्वी कञ्जजातोत्तमाङ्गधृक् विष्णुनेत्रप्रपूज्याङ्घ्रिर्मधुसूदनसूदनः विचाररहितो मानी मनस्वी कालनाशनः सोमसूर्याग्निनयनो भीमो भव्यो युगान्तकृत् सरस्यो धूम्रकेशाङ्गो बभ्रुशो भयहारकः वाताशनधरो गर्तो कैलासनिलयः स्वराट् तुराशाट्पूजितपदो वेदवाजिप्रियो युवा सनातनदीनदयो वसुषेणः प्रसादकृत् स्तुतिप्रियो वास्तुपोथ हव्यकव्यभुगेश्वरः व्योमकेशो वामदेवः कृत्तिवासाः प्रभेदनः पशूनां पतिरातन्यो विघसाशीमखान्तकः आषाढः पार्वतीनाथो घोररुद्रो महेश्वरः कपालपाणिर्मृगधृका पादुका पादपद्मभूः
वेनो वैन्यो वैद्युतात्मा गतिदो मुक्तिदायकः विषाभरणभूषाढ्यो मृडो परिदृढोऽन्तकः पत्राविच्छेदको देवो वेदगीतः पुरान्तकः विरागो विकटो मुण्डस्तण्डुप्रीतो भयावहः विशालवक्षा भक्ताढ्यस्त्रिपुण्ड्रललितालिकः चक्षुःस्रवो महाहारो रुद्राक्षवलयोज्ज्वलः गणाधिपो गणश्रेष्ठः शतधन्वा सहस्रधृक् विश्वेशः खण्डपरशुः शिवः शीतांशुभूषणः अखण्डनगकोदण्डश्चण्डिकेशप्रियो हरः गम्भीरो गगनान्तस्थः स्थाणुः सर्वशरीरगः ऊर्ध्वरेता महावीर्यो गणनाथोऽम्बिकाप्रियः जटाधरोऽन्धकहरस्त्रिशूली नीललोहितः गरादनो विरूपाक्षो भवः संसाररोगहृत् वसनाशो भगाक्षिघ्नो वामनो मन्मथान्तकः भवामयहरो योगी कर्ता सर्वस्वतन्त्रवान् अणोरणीयान् वरदो महतोऽपि महत्तरः सर्वतुर्कारको धन्वी कञ्जजातोत्तमाङ्गधृक् विष्णुनेत्रप्रपूज्याङ्घ्रिर्मधुसूदनसूदनः विचाररहितो मानी मनस्वी कालनाशनः सोमसूर्याग्निनयनो भीमो भव्यो युगान्तकृत् सरस्यो धूम्रकेशाङ्गो बभ्रुशो भयहारकः वाताशनधरो गर्तो कैलासनिलयः स्वराट् तुराषाट्पूजितपदो वेदवाजिप्रियो युवा सनातनदीनदयो वसुषेणः प्रसादकृत् स्तुतिप्रियो वास्तुपोथ हव्यकव्यभुगेश्वरः व्योमकेशो वामदेवः कृत्तिवासाः प्रभेदनः पशूनां पतिरातन्यो विघसाशीमखान्तकः आषाढः पार्वतीनाथो घोररुद्रो महेश्वरः कपालपाणिर्मृगधृका पादुका पादपद्मभूः वेनो वैन्यो वैद्युतात्मा गतिदो मुक्तिदायकः विषाभरणभूषाढ्यो मृडो परिदृढोऽन्तकः पत्राविच्छेदको देवो वेदगीतः पुरान्तकः विरागो विकटो मुण्डस्तण्डुप्रीतो भयावहः विशालवक्षा भक्ताढ्यस्त्रिपुण्ड्रललितालिकः चक्षुःस्रवो महाहारो रुद्राक्षवलयोज्ज्वलः गणाधिपो गणश्रेष्ठः शतधन्वा सहस्रधृक् विश्वेशः खण्डपरशुः शिवः शीतांशुभूषणः अखण्डनगकोदण्डश्चण्डिकेशप्रियो हरः गम्भीरो गगनान्तस्थः स्थाणुः सर्वशरीरगः ऊर्ध्वरेता महावीर्यो गणनाथोऽम्बिकाप्रियः जटाधरोऽन्धकहरस्त्रिशूली नीललोहितः गरादनो विरूपाक्षो भवः संसाररोगहृत् वसनाशो भगाक्षिघ्नो वामनो मन्मथान्तकः भवामयहरो योगी कर्ता सर्वस्वतन्त्रवान् अणोरणीयान् वरदो महतोऽपि महत्तरः सर्वतुर्कारको धन्वी कञ्जजातोत्तमाङ्गधृक् विष्णुनेत्रप्रपूज्याङ्घ्रिर्मधुसूदनसूदनः विचाररहितो मानी मनस्वी कालनाशनः सोमसूर्याग्निनयनो भीमो भव्यो युगान्तकृत् सरस्यो धूम्रकेशाङ्गो बभ्रुशो भयहारकः वाताशनधरो गर्तो कैलासनिलयः स्वराट् तुराषाट्पूजितपदो वेदवाजिप्रियो युवा सनातनदीनदयो वसुषेणः प्रसादकृत् स्तुतिप्रियो वास्तुपोथ हव्यकव्यभुगेश्वरः व्योमकेशो वामदेवः कृत्तिवासाः प्रभेदनः पशूनां पतिरातन्यो विघसाशीमखान्तकः
आषाढः पार्वतीनाथो घोररुद्रो महेश्वरः कपालपाणिर्मृगधृका पादुका पादपद्मभूः वेनो वैन्यो वैद्युतात्मा गतिदो मुक्तिदायकः विषाभरणभूषाढ्यो मृडो परिदृढोऽन्तकः पत्राविच्छेदको देवो वेदगीतः पुरान्तकः विरागो विकटो मुण्डस्तण्डुप्रीतो भयावहः विशालवक्षा भक्ताढ्यस्त्रिपुण्ड्रललितालिकः चक्षुःस्रवो महाहारो रुद्राक्षवलयोज्ज्वलः गणाधिपो गणश्रेष्ठः शतधन्वा सहस्रधृक् विश्वेशः खण्डपरशुः शिवः शीतांशुभूषणः अखण्डनगकोदण्डश्चण्डिकेशप्रियो हरः गम्भीरो गगनान्तस्थः स्थाणुः सर्वशरीरगः ऊर्ध्वरेता महावीर्यो गणनाथोऽम्बिकाप्रियः जटाधरोऽन्धकहरस्त्रिशूली नीललोहितः गरादनो विरूपाक्षो भवः संसाररोगहृत् वसनाशो भगाक्षिघ्नो वामनो मन्मथान्तकः भवामयहरो योगी कर्ता सर्वस्वतन्त्रवान् अणोरणीयान् वरदो महतोऽपि महत्तरः सर्वतुर्कारको धन्वी कञ्जजातोत्तमाङ्गधृक् विष्णुनेत्रप्रपूज्याङ्घ्रिर्मधुसूदनसूदनः विचाररहितो मानी मनस्वी कालनाशनः सोमसूर्याग्निनयनो भीमो भव्यो युगान्तकृत् सरस्यो धूम्रकेशाङ्गो बभ्रुशो भयहारकः वाताशनधरो गर्तो कैलासनिलयः स्वराट् तुराषाट्पूजितपदो वेदवाजिप्रियो युवा सनातनदीनदयो वसुषेणः प्रसादकृत् स्तुतिप्रियो वास्तुपोथ हव्यकव्यभुगेश्वरः व्योमकेशो वामदेवः कृत्तिवासाः प्रभेदनः पशूनां पतिरातन्यो विघसाशीमखान्तकः आषाढः पार्वतीनाथो घोररुद्रो महेश्वरः कपालपाणिर्मृगधृका पादुका पादपद्मभूः वेनो वैन्यो वैद्युतात्मा गतिदो मुक्तिदायकः विषाभरणभूषाढ्यो मृडो परिदृढोऽन्तकः पत्राविच्छेदको देवो वेदगीतः पुरान्तकः विरागो विकटो मुण्डस्तण्डुप्रीतो भयावहः विशालवक्षा भक्ताढ्यस्त्रिपुण्ड्रललितालिकः चक्षुःस्रवो महाहारो रुद्राक्षवलयोज्ज्वलः गणाधिपो गणश्रेष्ठः शतधन्वा सहस्रधृक् विश्वेशः खण्डपरशुः शिवः शीतांशुभूषणः अखण्डनगकोदण्डश्चण्डिकेशप्रियो हरः गम्भीरो गगनान्तस्थः स्थाणुः सर्वशरीरगः ऊर्ध्वरेता महावीर्यो गणनाथोऽम्बिकाप्रियः जटाधरोऽन्धकहरस्त्रिशूली नीललोहितः गरादनो विरूपाक्षो भवः संसाररोगहृत् वसनाशो भगाक्षिघ्नो वामनो मन्मथान्तकः भवामयहरो योगी कर्ता सर्वस्वतन्त्रवान् अणोरणीयान् वरदो महतोऽपि महत्तरः सर्वतुर्कारको धन्वी कञ्जजातोत्तमाङ्गधृक् विष्णुनेत्रप्रपूज्याङ्घ्रिर्मधुसूदनसूदनः विचाररहितो मानी मनस्वी कालनाशनः सोमसूर्याग्निनयनो भीमो भव्यो युगान्तकृत् सरस्यो धूम्रकेशाङ्गो बभ्रुशो भयहारकः वाताशनधरो गर्तो कैलासनिलयः स्वराट् तुराषाट्पूजितपदो वेदवाजिप्रियो युवा सनातनदीनदयो वसुषेणः प्रसादकृत् स्तुतिप्रियो वास्तुपोथ हव्यकव्यभुगेश्वरः
व्योमकेशो वामदेवः कृत्तिवासाः प्रभेदनः पशूनां पतिरातन्यो विघसाशी मखान्तकः आषाढः पार्वतीनाथो घोररुद्रो महेश्वरः कपालपाणिर्मृगधृका पादुका पादपद्मभूः वेनो वैन्यो वैद्युतात्मा गतिदो मुक्तिदायकः विषाभरणभूषाढ्यो मृडो परिदृढोऽन्तकः पत्राविच्छेदको देवो वेदगीतः पुरान्तकः विरागो विकटो मुण्डस्तण्डुप्रीतो भयावहः विशालवक्ष्या भक्ताढ्यस्त्रिपुण्ड्रललितालिकः चक्षुःस्रवो महाहारो रुद्राक्षवलयोज्ज्वलः गणाधिपो गणश्रेष्ठः शतधन्वा सहस्रधृक् विश्वेशः खण्डपरशुः शिवः शीतांशुभूषणः अखण्डनगकोदण्डश्चण्डिकेशप्रियो हरः गम्भीरो गगनान्तस्थः स्थाणुः सर्वशरीरगः ऊर्ध्वरेता महावीर्यो गणनाथोऽम्बिकाप्रियः जटाधरोऽन्धकहरस्त्रिशूली नीललोहितः गरादनो विरूपाक्षो भवः संसाररोगहृत् वसनाशो भगाक्षिघ्नो वामनो मन्मथान्तकः भवामयहरो योगी कर्ता सर्वस्वतन्त्रवान् अणोरणीयान् वरदो महतोऽपि महत्तरः सर्वतुर्कारको धन्वी कञ्जजातोत्तमाङ्गधृक् विष्णुनेत्रप्रपूज्याङ्घ्रिर्मधुसूदनसूदनः विचाररहितो मानी मनस्वी कालनाशनः सोमसूर्याग्निनयनो भीमो भव्यो युगान्तकृत् सरस्यो धूम्रकेशाङ्गो बभ्रुशो भयहारकः वाताशनधरो गर्तो कैलासनिलयः स्वराट् तुराषाट्पूजितपदो वेदवाजिप्रियो युवा सनातनदीनदयो वसुषेणः प्रसादकृत् स्तुतिप्रियो वास्तुपोथ हव्यकव्यभुगेश्वरः व्योमकेशो वामदेवः कृत्तिवासाः प्रभेदनः पशूनां पतिरातन्यो विघसाशी मखान्तकः आषाढः पार्वतीनाथो घोररुद्रो महेश्वरः कपालपाणिर्मृगधृका पादुका पादपद्मभूः वेनो वैन्यो वैद्युतात्मा गतिदो मुक्तिदायकः विषाभरणभूषाढ्यो मृडो परिदृढोऽन्तकः पत्राविच्छेदको देवो वेदगीतः पुरान्तकः विरागो विकटो मुण्डस्तण्डुप्रीतो भयावहः विशालवक्ष्या भक्ताढ्यस्त्रिपुण्ड्रललितालिकः चक्षुःस्रवो महाहारो रुद्राक्षवलयोज्ज्वलः गणाधिपो गणश्रेष्ठः शतधन्वा सहस्रधृक् श्रीशिवरहस्यान्तर्गते ईश्वरप्रोक्तं मार्गशीर्षमासकृते शिवशताष्टनाम स्तोत्रम्।